स्वस्य कीर्ते दिननप्तिदित्यन्तमोदानन्दमुवापुलोकः तत्तप्रदीपापतिको गणेनामक्षावायाम् अवतारुलीलाम् हरिः ओम् यज्ञेः विष्णो वेदत्पुत्रदायदामोजपुष्यतविश्वामार्जक आख्यामदात्मायं व्यासहस्रतेन दाता दातास्पद मन्यकेन्द्रोः मन्नुरेवाच देवो मन्यरो भूतापुरोणो जातवेदाः मन्यं विजाय देवानो धीर्यावागिनोः मन्योतपाजातोजाः अवीः मन्योदस्त्रवीः यामुजाजा विजाविजाहित्रोहुन्न उग्रं देवाजोः रन्नारोद्रेव देवजुम् एकरत्नम् एकोः वमाडायुगं विजं वेदं जीजादय कर्तकृत्तयाः हिमन्तं गोजं हरियाय कुन्दय उजेरचन्द्रायुमानमुप्रभोः भोस्माकं मन्योदिपावायः क्रियन्ते नाम कृत्ताशयत आबभूत आपोः जासजापत्रता गुप्तारम् कुर्बाः मन्योस्सह मे देहे दे दिवानश्च संवदय तं द्रष्टनमुभयं प्रभागतवत्वभ्यं दत्तावृत्तवद्यः विगम्बलाः दादुराः अपलायन् त्वां ॐ हरि ॐ सहस्राख्य पुरुषः सहस्राख्य सहस्रवासुभोहुं विश्वतोरुद्वादिशिजाङ्गुलं पुरुषवेदेकं सर्वं यद्भूतं व्यक्तव्यं मृदानत्तस्तेजानः निदन्नेनादुरोहदे एतावानिष्टमयः यज्ञेन गमानन्ददेवः दानिधर्माः निमृतमान्याः दन्न हराकं यमानसिकत्रपूर्वेः ताच्छादन्ते देवाः उग्रं वेद महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वेद महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वेद महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वेद महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ उग्रं वीर महाविष्णं जलन्तं दुरवदोमुखं नरिहिमं तीक्ष्णं भद्रं मृत्यो मृत्यो नमाम्यहम् ॐ
उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णुं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णुं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ
उग्रं वीरमहाविष्णुं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णुं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णुं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णुं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णुं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णुं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णुं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ उग्रं वीरमहाविष्णुं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो राघवेन्द्राय नमः ओम श्री राघवेन्द्राय नमः ओम श्री राघवेन्द्राय नमः ओम श्री राघवेन्द्राय नमः श्री राघवेन्द्राय नमः ओम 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 श्री राघवेन्द्राय नमः इष्टिष्टार्थमन्दिरः जपितात्मादिदानित्यं निष्ठार्थकन्न संशय हम दोषात्माने दीर्घदत्तवान् दानन्दनं वपुतलाभं दासिंवत्सरं दीर्घमायुः दीर्घमायुष्ये शान्ति पुट्टि तुट्टि शास्तुः शतमानन्दाभिषेवेन्द्रिये प्रतिष्ठति।
ध्यासन्ते देवाः गिडकाय कर श्रीवत्समाय